नमो नमः। मम नाम वीर सनातन पूर्णेन्दुरायः। अहम नागार्जुनोमेश संस्कृत महाविद्यालय तनवणी दरभंगा महाविद्यालयस्य सहचार्य अस्मि। विषय अस्ति साहित्यम्। अध्याप्य शीर्षकः अस्ति साहित्य दर्पणस्य षष्ठ परिच्छेदः। कक्षा अस्ति शास्त्री प्रतिष्ठा द्वितीय खण्डः। इदानीं संस्कृत साहित्ये नाटकस्य बहु प्रसिद्धं नाटकं बहु प्रसिद्धम् अस्ति। इदानीं किम् अस्ति षष्ठ परिच्छेदे विश्वनाथः साहित्य दर्पणकारः उक्तवान् यत् नाटकं किम् अस्ति, किमर्थं नाटकं करोमि, तस्य उपरि बृहत् चर्चाः सन्ति। तर्हि किम् अस्ति संस्कृत साहित्ये वैदिक युग युगात् नाटकानां परम्पराः प्रवाहः विद्यते। वैदिक युग कालात् एव नाटकस्य परम्पराः जाताः। नाटकं शब्दोऽयं नटधातोः निष्पन्नो वर्तते। नटधातोः निष्पन्नो वर्तते यस्य अर्थाः सन्ति नृत्यम् अभिनयः अनुकरणञ्च। नृत्यं वदति अभिनयः अनुकरणञ्च। एताङ्गभूतानां ताण्डवलास्य नृत्यानां ताण्डवः यः शङ्करः नृत्यं करोति सः ताण्डवः, यः भगवती पार्वती करोति सः लास्यः। तर्हि किम् अस्ति नाटकः अभिनयगीतवाद्यादीनां च सम्बन्धः शङ्कर पार्वती प्रजापति नारदादिभिः प्राचीनग्रन्थेषु वर्णितः। छात्रौ सर्वे जनाः उक्तन्ते नाटकः संवादयोजना अस्ति। इदानीं वैदिककालात् परम्पराः भारतवर्षे सन्ति। सर्वेन्द्रियाणां नयनं प्रधानम। सभी इंद्रियों में नयन प्रधान होता है। इंद्रियार्थ सन्निकर्ष जन्यम ज्ञानम प्रत्यक्षम। कहते हैं इंद्रियार्थ सन्निकर्ष ज्ञान से जो होता है ज्ञान वो प्रत्यक्ष होता है। लोके विद्यमानानाम इति वृत्तानाम घटनानां व चित्रणमेव नाटकम। नाटकान्तं हि साहित्यम् इति महाकवि कालिदासेन उक्तवान्। नाट्यं भिन्न रुचेर जनस्य बहुधाप्येकम समाराधनम। संस्कृत साहित्ये 10 रूपकान्यष्ट 18 रूपकाणि सन्ति। 10 रूपकाराः धनञ्जयः उक्तवान् 18 रूपकाणि सन्ति। इदानीं पश्यतु नाटकस्य परिभाषाः। काव्येषु नाटकं रम्यम् अवस्थानुकरणम् एव नाटकम् अस्ति। अवस्था विशेषस्य अनुकरणं कृत्वा मनोरंजनं प्राप्तिकरणमेव नाटकम्। अवस्थानुकृति नाट्यं नाट्यशास्त्रं पंचमो वेदः इति भरतमुनिः मन्यते। रूपारोपात्तरूपकम्। इदानीं विषयः अस्ति षष्ठ परिच्छेदे साहित्य दर्पणकारः रूपकं परिभाषयन् साहित्य दर्पणकार विश्वनाथः कविराजः अर्थात दृश्यकाव्यं नटे रामादिस्वरूपा रूपाद्रमित्युच्यते। अंगेन वचनेन वंशरचना स्तंभ स्वेदादिभिश्च समयुधिष्ठिरादीनाम अवस्थानुकरण अभिनय पदपदार्थहार्यं सहेव नटे समादिरूपरूपात् रूपकम् इत्युच्यते। तत्र रूपकानि तो 10 एव यथा। रूपकस्य क्या भेद को क्या है 10 प्रकार के होते हैं। नाटकम प्रकरणम भानः व्यायोगः समवकारः डिमः इह मृगः अंकः वीथिः प्रहसनं च। नाटकं किम् अस्ति कथयति। नाटकं ख्यातवृत्तं स्यात् पंचसन्धि समन्वितं विलसद्धैर्यादि गुणवदयुक्तं नाना विभूतिभिः। कहते हैं अत्र ख्यातम रामायणादि प्रसिद्धम वृत्तम। रामायण के सदृश प्रसिद्ध वृत्ति होना चाहिए। यथा रामचरितादि उदाहरणम अभिज्ञान शाकुंतलम स्वप्नवासवदत्तम प्रतिमा नाटकम इत्यादि। अभिनयस्य स्वरूप निरूपणं कथयति विश्वनाथः। भवेदभिनयो अवस्थानुकारः स चतुर्विधः आंगिको वाचिकश्चैर्माहार्य सात्विकस्तथा। छात्रो पूर्व कक्षायाः अहं कक्षामध्ये उक्तवान् विभावानुभाव व्यभिचारी भावाश्च रस उत्पत्ति। तर्हि किम् अस्ति इदानीम् अभिनयस्य स्वरूपम् उक्तवान्।
अभिनयस्य क्या होता है? स्वरूपम उक्तवान् भवेद भिन्नो अवस्थानुकारः स चतुर्विधः आंगिको वाचिकश्चैव आहार्यः सात्विकस्तथा। तर्हि किमस्ति? अवस्थानुकरणस्य चत्वारः प्रकाराः सन्ति। इदानीं श्यामपट्टोपरि किमपि लिखितुं शक्नोमि, लिखामि। इदानीं पश्यतु, अवस्थानुकरण, अवस्था अनुकरण चत्वार, अभिनयः, अभिनयः नयस्य चत्वारः प्रकाराः। तर्हि किमस्ति? प्रथममस्ति आंगिक, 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 आंगिकः किमस्ति? अंगेन सम्पादितः, अंगेन, अंगेन सम्पादितः, सम्पादितः। द्वितीयमस्ति वाचिकः, वाचिकः वाणी द्वारा, वाणी द्वारा सम्पादितं भवति, वाणी द्वारा सम्पादितः। तृतीयः अस्ति आहार्यः, आहार्यः, आहार्य किमस्ति? वेशभूषा द्वारा सम्पादितः, वेशभूषा द्वारा सम्पादितः। चतुर्थमस्ति सात्विकः, सात्विकः, सात्विकः किमस्ति? कथयति मनोभावानां, मनोभावानां, मनोभावानां आविष्कारम्, आविष्करणेन सम्पादितः, आविष्करणेन, आविष्करणेन सम्पादितः, सम्पादितः, आविष्करणेन सम्पादितः। इदानीं कथयति आंगिकः, वाचिकः, आहार्यः, सात्विकः, आसात्विकः मनोभावम् आविष्करणेन सम्पादिता। नटे रंगादिभिः सम युधिष्ठिरादीनामेव स्थानुकरणम् अभिनयः। अभिनयः किमस्ति? यस्य चरितस्य अभिनयं करोति, अनुकरणं करोति, स एव अभिनयः। सामाजिकानामभिमुख्येन साक्षात्करणेन नीयते प्राप्यते अर्थे अनेन अभिनयः। रूपकस्य अतिरिक्तं रूपक उपरूपकाष्टादशभेदाः सन्ति। इदानीं किम् अस्ति? साहित्यदर्पणकारः कथयति रूपकाः 10 सन्ति, नाटकस्य 10 भेदाः प्रमुखारूपेण अस्ति, परन्तु उपरूपकस्य अपि, उपरूपकः, उपरूपकस्य, उपरूपकस्य अपि 18 भेदाः, 18 भेदाः सन्ति, 18 भेदाः सन्ति। कः कः अस्ति भो? कथयति नाटिका। किमस्ति? नाटिका। प्रथममस्ति नाटिका, द्वितीयमस्ति त्रोटकं गोष्ठी, त्रोटकं, तृतीयं गोष्ठी, तृतीयं चतुर्थकम् अस्ति षट्कः, षट्कः नाट्यरासकः, नाट्यरासकः। षष्ठम् अस्ति प्रस्थानं, प्रस्थानं। सप्तमम् अस्ति उल्लाप्य, उल्लाप्य अस्ति। अष्टमम् अस्ति त्रोटकः, अष्टमम् अस्ति काव्य। नवम अस्ति, नवम अस्ति प्रेङ्खण, प्रेङ्खण, प्रेङ्खणम् अस्ति, प्रेङ्खणं, प्रेङ्खणं। दशम अस्ति राशकः, रासकः। एकादश अस्ति संलापः, संलापः। द्वादशम अस्ति श्रीगदित, श्रीगदित। अस्य त्रयोदश अस्ति, त्रयोदशः किमस्ति? शिल्पकः, शिल्पकः, शिल्पकः। चतुर्दशी अस्ति, तस्य नाम अस्ति विलासिका, विलासिका, विलासिका। पंचदश,
तस्य नाम अस्ति दुर्मल्लिका। दुर्मल्लिका मल्लिका दुर्मल्लिका। षोडश अस्ति प्रकरणी। प्रकरणी प्रकरणी। सप्तदश अस्ति हल्लीशक। हल्लीशक। अष्टादश अंतिमम् अस्ति अष्टादश भणिका। भणिका। साहित्य दर्पणे किम् अस्ति? साहित्य दर्पणे यानि प्रसिद्धम् अस्ति 10 नाटकस्य 10 प्रकाराः। तर्हि किम् अस्ति? इदानीम् उपरूपकस्य 18 भेदाः अस्ति। साहित्य दर्पणे सम्यक् रूपेण तस्य उपरि विशिष्ट चर्चाः अस्ति। एकदा पुनः छात्रो नाटिका प्रथमम् अस्ति नाटिका, त्रोटकः, गोष्ठिः, सट्टकः, नाट्यरासकः। षष्ठ अस्ति प्रस्थानम्, उल्लाप्य, काव्य, प्रेङ्खण, रासक, संलाप, श्रीगदिता, शिल्पकः, विलासिका, दुर्मल्लिका, प्रकरणी, हल्लीशक और भणिकाः। अष्टादश इदानीं भेदाः सन्ति। रूपकः यः अस्ति वाक्यार्थाभिनयात्मकम् उच्यते। वाक्यार्थ अभिनयात्मकं यः उच्यते स एव रूपकः। परन्तु उपरूपकः किम्? तथयति पदार्थभिन्नात्मकं। पदार्थभिन्नात्मकम् उच्यते। पदार्थभिन्नात्मकं यः उच्यते स एव उपरूपकः। उपरूपकस्य उपरूपक स्वरूप रूपकस्य च उपरूपकस्य भेदः काल्पनिका न अस्ति भो। काल्पनिका न अस्ति अपि तु वास्तविकः अस्ति। रूपकं नाट्यम् अस्ति च उपरूपकः नृत्यम् अस्ति। उपरूपकः किम् अस्ति? नृत्यम् अस्ति। नाट्यं रसाश्रयं भवति, रसाश्रयं भवति। तथा च उपरूपकं नृत्यं भावाश्रयं भवति। नाट्यवेदे उपरूपकस्य विमर्श परंपरा सर्वप्रथम संभवतया नाट्याचार्यः कोहलेन प्रारंभः जाता। महर्षि कोहलेन नाट्याचार्यः पुरातन नाट्याचार्य कोहलेन कोहल महोदय कोहलः सः प्रारंभकाले एव उपनाटकस्य उपरि विशिष्ट चर्चा स्वकीये ग्रन्थे कृतवान्। अभिनव भारतीकारस्य उक्ति अस्ति प्रयोगास्य प्रयोगाय प्रयोगत इति व्याख्याने प्रयोगत इति विफलमेव। उक्ताख्याने तु कोहलादि लक्षित तोटक सट्टक रासकादि संग्रह फलम अभिनव भारती। आचार्य धनिकः अपि उपरूपकाणाम् उपरि किमपि नित्यभेदं मन्यते। कथयति डोम्बे श्रीगदितं भाणो भाणे प्रस्थान रासकाः काव्यं च सप्तम नृत्यस्य भेदः अस्तु यस्तेऽपि भाणवत्। यानी 10 रूपकस्य अस्ति 10 रूपके एतत् चर्चा अस्ति। अर्थात् कथयति रूपकः रसाश्रयः काव्यप्रबन्धः कारणेन नाट्यभेदः अस्ति। तथा च उपरूपकः अस्ति भावाश्रय कारणेन नित्यभेदः अस्ति। रूपकस्य अभिनये चतुर्विध अभिनयस्य अपेक्षा अस्ति। तथा च चतुर्विध अभिनयस्य अपेक्षा वाचिक आहार्य इदानीं अस्ति वाचिक आहार्य सात्विक और आंगिक। परंतु किम् अस्ति उपरूपकस्य अभिनये आंगिक अभिनयस्य बाहुल्यं भवति भो। आंगिक अभिनयस्य बाहुल्यम् उपरूपके भवति। भावाश्रयम् अस्ति उपरूपकः। उपरूपकस्य प्रकार भिन्न भिन्न नाट्याचार्याणां मते भिन्नं भिन्नं जातः। तर्हि किमस्ति भोजराजस्य श्रृंगार प्रकाशे 14 उपरूपकाः मन्यते। शारदातनयस्य भाव प्रकाशने 18 रूपकाः सन्ति। साहित्य दर्पणस्य उपरूपक निरूपणं शारदातनयानुसारेण विश्वनाथः कृतम् अस्ति। इदानीं तृतीयं किम् अस्ति? इदानीं नाटकस्य उपरि नाटकस्य कथं भवेत् एतस्य उपरि नाटकस्य शरीरं किम् अस्ति, शरीरे किं किम् अस्ति तस्य उपरि विश्वनाथः स्वकीय कारिकाः षष्ठपरिच्छेदस्य कारिका सप्तम अष्टमं नवम वा दशमं मध्ये संपूर्ण रूपेण कथितम् अस्ति लिखितम् अस्ति। नाटकं ख्यातवृत्तं स्यात् पंचसन्धि समन्वितं विलासद्यायादि गुणवद्युक्तं नाना विभूतिभिः दुख सुख दुःख समुद्भूति नाना रस निरन्तरं
पंचाधिकादश परास्त्रांका परिकीर्तिताः प्रख्यातवंशो राजर्षि धीरोदात्त प्रतापवान दिव्यो वाग्गुण वरान्यो मतः एक एव भवेदांगे सिंगारो वीर एव वा अन्यमन्ये रसा सर्वे कार्यो निर्वहणो अद्भुतः चत्वारा पंचवा मुख्या कार्य व्यापृत पुरुषः गोपुच्छग्र समाग्रम तो वंदनम तस्य कीर्तितम्। तर्हि इदानीं कारिका मध्ये सर्वम् उक्तवान्। नाटकस्य शरीरस्य रचना कथं भवेत् कथयति दर्पणकारः प्रसिद्धवृत्तम् आवश्यकी अस्ति। नाटकस्य कृते प्रसिद्धवृत्तस्य यथा रामादि यथा दुष्यन्तादि नाटकस्य शरीरे किमस्ति पंचसन्धि समन्वितं यथा मुखसन्धि प्रतिमुखसन्धि गर्भसन्धि विमर्श संधि निर्वहन संधि। नाटकस्य शरीरे पंच अर्थ प्रकृत्याः भवन्ति भो। प्रथमम् अस्ति बीज बिंदु पताका प्रकरी कार्यार्थ प्रकृतयः। पंचमम् अस्ति नाटकस्य शरीरे पंच अवस्थाः यथा प्रथमम् आरम्भः द्वितीय प्रयत्न तृतीय प्रत्याशः चतुर्थी नियताप्ति पंचमं फलागमम्। 10 अंकः भवेत् इति नाटकस्य उपरि आवश्यकी अस्ति। नायकः किमर्थं कथं भवेत् धीरोदात्त गुणयुक्त नायकः भवेत्। दिव्यः कथयति दर्पणकारः दिव्य भवेत् यानी देवलोकस्य निवासी भवेत्। अदिव्यापि वर्तते मर्त्यलोकस्य निवासी वर्तते और दिव्यः किन्तु मानवरूपे विराजमानः सहेव दिव्यः। दिव्यचरितस्य अभिप्रायः श्रीकृष्णमिति सदृशः। भगवतावतार मानवलोक मानव सदृश व्यवहारं यः करोति स एव दिव्यः। रूपकस्य शरीरे एक एव अंगिरसः श्रृंगार वा वीररसः भवेत्। सुख दुःख समुद्भवः राजर्षि जनस्य अभिप्रायः दुष्यन्तादि समानं राजवंशोद्भव भवेत्। गोपुच्छाग्र समान तात्पर्यं किमस्ति। गोपुच्छस्य केशः कुत्रापि दीर्घः कुत्रापि लघु भवति। तादृशं नाटके अपि कुत्रापि वृत्तवर्णनं दीर्घः जातः लघु वर्तते कुत्रापि लघु जातः। नाटकस्य संवादः तादृशे नाटके अपि कुत्रापि वर्णनं दीर्घः जाता मुखसन्धि मध्ये समाप्तं जाता कुत्रापि प्रतिमुखसन्धि मध्ये समाप्तं जातः कुत्रापि विमर्शे कुत्रापि निर्वहणे। एतादृश व्यवहारं गोपुच्छाग्र समानं भवति। गोपुच्छाः एक समान न भवति हि गोपुच्छस्य केशाः सन्ति एक समान न वर्तते। तादृशमेव नाटकस्य इदानीं चर्चा नाटकस्य तादृशम् एव अवस्था भवेत् इति हि उपमाः तुलनात्मक अध्ययनं सः कृतमस्ति। इदानीम् अस्मिन् वर्गे किञ्चित् अहं विश्वनाथस्य संप्रदाय काव्यदर्पणस्य उपरि वस्तुनिष्प्रस्तुतराणि सन्ति। प्रथमम् अस्ति आचार्य विश्वनाथ कस् संप्रदायस्य आचार्यः। उत्तरमस्ति रस संप्रदायस्य। विश्वनाथेन काव्यस्य किं लक्षणं कृतं वाक्यमरसात्मकं काव्यं। काव्यस्य मते वक्रोक्तिस्तु अलङ्कारा एवमास्ति। विश्वनाथ मते काव्य शरीरे रसस्य का स्थिति वर्तते आत्मरूपा। साहित्य दर्पणे कस्य शैली विलोक्यते काव्य प्रकाशस्य शैली विलोक्यते। शब्दस्य मुख्याः शक्तिका अविधः मुख्यार्थवादे सति प्रयोजनवशात् रूढिवशाद्वा या वृत्ति प्रयुज्यते सा कास्ति लक्षणा अस्ति। विरतास्वविधाद्यासु यथार्थो बुध्यते परः शः कः वृत्ति व्यञ्जनः वृत्तिः। गंगायां घोषः इत्यत्र लक्षण मूला शब्दादि व्यञ्जन गंगा पदात् को अर्थ बोध्यो सत्य पावनत्वाद यतिशयः गंगायां घोषा उदाहरणे अस्मिन् का लक्षणा
प्रयोजन मूला लक्षणाः योग्यता कांक्षा सत्य युक्त पदोच्चय कह वाक्यम योग्यता कांक्षा सन्निधि संयुक्त पदोच्चय कह वाक्यम शाब्दी व्यंजना कतिविधा द्विविधाः सन्ति। इदानीं वर्गे इदानीं हम स्वकीय कक्षाः इदानीं पूर्णं जाताः पुनर्मिलामः। नमो नमः। जयतु संस्कृतम, वदतु संस्कृतम। कोरोना हारेगा, भारत जीतेगा। जय